षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदाम भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीं बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदाम भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीम् बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदां भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीं बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदाम भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीम् बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदां भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीं बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदां भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीम् बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः षोडशी स्तुतिः बालव्यक्त विभाकरामित निभाम्भव्य प्रदां भारतीम् ईषत् फुल्ल मुखाम्बुजस्मितकरैराशा भवन्धापहाम् पाशां साभयमङ्कुशं च वरदं संविव्रती भूतिदां राजन्तीं चतुरम्बुजाकृतिकरैर्भक्त्या भजे षोडशीं बालार्कमण्डला भासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशशराश्चापं धारयन्तीं शिवां भजे इति षोडशी स्तुतिः